पुष्पदीकृतवारासिं मसकीकृतराक्षसम् रामायण महामाला रत्नं वंदे नीलात्मजम् अंजनानंदनम् वीरम् जानकीशोकनाशनम् कपीसमक्षहंतारम् वंदे लंकाभयंकरम् उल्लंघ्य सिंधुसलिलम् सलिलम् यशोकवह्निम् जनकात्मजाय अदाय तेनैव ददाह लंका नमामि तं प्रांगली राजनेयम् आंजनेयमतिपाटलाननम् कांचनाद्रिकमनीय विग्रहम् पारिजात तरुमालवासिनम् भावयामि पवमानवंदनम् भावयामि पवमानवंदनम् यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् बाष्पवारी परिपूर्णलोचनम् मारुतिं नमत राक्षसांतकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं ओम शांति शांति शांति। यत्र यत्र रघुनाथ कीर्तनम्
तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः। रामायण महा
रत्नं वंदे नीलात्मजं अञ्जनानन्दनं वीरं जानकेशोकनासनं कपीसमक्षहन्तारं वंदे लंकाभयंकरं उल्लंघ्य सिंधुसलिलं सलिलं यशोकवह्निं जनकात्मजाय अदाय तेनैव ददाह लंका नमामि तं प्रांगली राजनेयम् आंजनेयमतिपाटलाननम् कांचनाद्रिकमनीय विग्रहम् पारिजात तरुमालवासिनम् भावयामि पवमान वंदनम् भावयामि पवमान वंदनम् यत्र यत्र रघुनाद कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसांतकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णम् ओम शांति शांति शांति। मनोज
जबं मारुत तुल्य वेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं ओम शांति शांति शांति। जानकी शोकनाशनम्
कपी समक्ष हन्तारं वंदे लंकाभयंकरं उल्लंघ्य सिंधु सलिलं सलिलं यशोकवह्निं जनकात्मजायः अदायते नैव ददाह लंका नमामि तं प्रांगली राजनेयम् आंजनेयमतिपाटलाननम् कांचनाद्रिकमनीय विग्रहम् पारिजात तरुमालवासिनम् भावयामि पवमान वंदनम् भावयामि पवमान वंदनम् यत्र यत्र रघुनाद कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसांतकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं ओम शांति शांति शांति। वातात्मजं वानरयूथमुख्यम्
सांख्यम श्रीरामदूतम शिरसा नमामि श्रीरामदूतम शिरसा नमामि संपूर्णम् ओम शांति शांति शांति। शांति शांति।